नमस्ते प्रिय प्रेक्षकाः। अत्र चतुर्ग्रहयोग चर्चामेव अहं करोमि। अत्र चतुर्ग्रहयोगे अन्तर्गताः ग्रहाः आदित्यः, बुधः, गुरुः, शुक्रः। आत्मप्रभावकारः आदित्यः। द्वौ आचार्यौ देवाचार्यः गुरुः, असुराचार्यः शुक्रश्च। पुनः विद्वान् बुधश्च। एषः योगः सुयोगः भवति। योगेऽस्मिन् अत्र आचार्येण विपरीतं फलमपि अत्यन्तं समीचीनमिति भवन्तः जानन्तु। प्रथममहं श्लोकं पठामि, भवन्तः शृण्वन्तु। धनवान् सुखप्रदान सिद्धार्थो बन्धुमान् प्रकृष्टश्च भानुबुध जीवशुक्रेर्भवति पुमान् एकराशिगतैः। अतः श्लोकस्य सारांशः अर्थः अहं विशदीकरोमि। योगेऽस्मिन् जातः पुमान्। चतुर्णां ग्रहाणां योगे सञ्जातः पुमान् कीदृशः भवति? सः धनवान् भवति। धनमस्य अस्ति इति धनवान्, सः सम्पन्नः भवति, धनिकः भवति इत्यर्थः। पुनः सः सुखप्रधानः भवति। सुखं प्रधानम् अस्य इति सुखप्रधानः, सः सुखलोलुपः भवति इत्यर्थः। पुनः सः सिद्धार्थः भवति। सिद्धः अर्थः यस्य सः सिद्धार्थः, सः पुरुषार्थसाधकः भवति इत्यर्थः। पुनः सः बन्धुमान् भवति। बन्धुः अस्य अस्ति इति बन्धुमान्, सः सुबन्धुयुक्तः भवति। अस्य शोभनाः बान्धवाः एतज्जनस्य नरस्य लभन्ते इत्यर्थः। पुनः सः प्रकृष्टः भवति। अत्र प्रकृष्टः इत्यस्य पदस्य उत्कृष्टः भवति। सः सर्वोत्कृष्टगुणयुक्तः भवति। एतत्समये भूजातः नरः इत्यर्थः। एषः योगः समीचीनयोगः एव भवति। धन्यवादः।